अश्विनायज्वरीरिषोद्रवत्पाणी शुभस्पती पुरो भुजा च नश्यतम् अश्विना पुरो दंससा नराशबीरया धिया धिष्ण्यावना तं गिराः दस्रा युवाक वस्सुता न सत्या वृक्तबर्हिषः आयातं रुद्रवर्तनी इन्द्राया आहि चित्रभानो सुता इमे त्वायवाः अन्वीभिस्तना आपूता साः इन्द्राया आहि धियेशितो विप्राजूतः सुतावतः उपब्रह्मा आनि बाघताः इन्द्राया आहि तूतो जान उपब्रह्मा आनि हरिवः सुते दधिष्वनश्च नाः ओमा आसश्चर्षनी धृतो विश्वे देवास आगत दाश्वांसो दाशुषस्सुतम् विश्वे देवासो अप्तुरस्सुतमागन्ततूर्णयः उस्रा इव स्वसराणी विश्वे देवासो असृध एहि मायासो अद्रुहाः मेधं जुषन्तवह्नायः पावका नः सरस्वती वाजे भर्वाजिनीवती यज्ञं वष्टु धिया वासुः चोदयित्री सूनृतानां चेतन्ति सुमतीनां यज्ञं दधे सरस्वती महो अर्नः सरस्वती प्रचेतयति केतुना धियो विश्वा विराजति हरिः ॐ।